शरणं देहि मे स्वामी विष्णुमाये शरणं देहि मे स्वामी विष्णुमाये शरणं देहि मे स्वामी विष्णुमाये भूर्भुवः सुवरोमिति दिग्बन्धः ध्यानम् ध्यायेत् उमापतिकूलिवागाभाग्यपुत्रम् वेत्रोज्ज्वलत्करतलं नयनाभिरामम् विश्वरूपवश्यगात्रम् महिषवाहनम् वाञ्छितार्थफलप्रदम् विष्णुमायाश्रियम्। ॐ नमो भगवते विष्णुमायाय। ॐ विष्णुं विष्णुमहारूपो शिवपुत्रो जनप्रभुः विश्वतः परमाध्यक्ष विश्वनाथ विशेषदृक् करजधारी सुराध्यक्षः सोममौलीशनन्दनः कामदः सकलः साक्षी विरूपाक्षप्रदर्दनः कामेश कोमलाङ्गश्च केशवः करुणाकरः कल्याणी वरदाङ्गः श्रीकल्याणफलदायकः सर्वशास्त्रपुराणश्च स्थाणवे भूतनायकः सुरार्चितसुराधीशो शूरशौर्यर्जनेश्वरः जटाधरो विक्रमाङ्गो जनसेवनतत्परः जितामित्रो विघ्ननाशो जानकीशः कर्मभटः ब्रह्मिष्ठो कर्मनिरतो ब्रह्मानन्दनन्दनः ब्रह्मादिवेद्य ब्रह्मज्ञो ब्रह्मकृद्ब्राह्मणप्रियः जलन्धर रिपुज्येष्ठो ज्येष्ठराजाधिसेवितः जलप्रियो जन्महीनो जालन्धरपीठस्थितः पार्वतीतनयः शम्भुः पवनानलसंयुतः पद्मनयनः पावनः परमैश्वर्यदायकः वेत्रधरच्चारुकेशः सूत्रशोभितकन्धरः गोत्रदेवगुरुश्रेष्ठः गात्रभूषितसुवेशः सूर्यतैजसः शोभाङ्गो सूर्यचन्द्रवरनेत्रः आर्यवंशप्रभुः प्रोक्तः कार्यकारणविशेषः नामपारायणप्रीतर्नन्दिकेशः सुरक्षणः कामेशमहिषीवन्द्यः कान्दारकुलदेवतः कम्बुग्रीवो गणाध्यक्षो कामसञ्जीवनौषधिः कालकण्ठो कामदहनो कामारितनयो निधिः नाट्यप्रियो नाट्यरूपो नाट्यरूपावतारकः
नक्षत्रो नीलचिकुरो नानावर्णनिरञ्जनः स्थूलकर्णस्थूलबाहो स्थरस्थिर्विचक्षणः स्थावराङ्गो अचलाङ्गश्च सकलतन्त्रविशेषः अग्रजो आदिशेषश्च अंशुमानभिमानकः अनिर्विण्णो अप्रमेयश्च अन्तर्यामी अनुत्तमः मूलाधाराम्बुजावासो मूलप्रकृतिरूपिणः मूलविद्या पूर्णविद्या मूल्याधिष्ठितप्रवरः स्वाधिष्ठानाम्बुजगतः वारिवाहगुणाश्रयः स्वस्ति कृत् स्वस्ति भुक् स्वस्ति कामी दुःस्वप्ननाशनः मणिपूरकचक्रस्थ अचलाग्निज्वालामुखः मणिद्वीपान्तर्गतः श्रीचक्रराजप्रजापतिः अनाहताब्जनिलयो वायुवाहनधर्मजः अनन्यपुण्डरीकाक्षप्राणदापन्नतारकः विशुद्धिकमलश्रेष्ठो वाग्मी हुङ्कारनायकः विशुक्रफलदानघो वीरशूरपराक्रमः आज्ञापीठस्थपापारी विज्ञानफलदायकः आञ्जनेयात्मरसज्ञो आयुर्वर्धनकारकः सहस्राराम्बुजगतत्तप्तसोमाब्जलोचनः सुमुखो सुपर्णो वरः सप्तस्वरेश सद्गुरु मुमुक्षुर्मोहनिर्भिन्नो महाप्रलयसाक्षिणः मुक्तिप्रदो मुक्तिरूपो मुक्ताभरणभूषितः सोमनाथो लोकनाथः सामगानशुभेक्षणः सारमती शूरसिंह विष्णुमायापरायणः भूतावासो मधुप्रीतो वेदसंरक्षणाच्युतः भूमिवन्द्यो भगाराध्यो कौळमार्गसुतत्परः देवेशो दण्डनीतीशो द्रोहिनाशक अंशुमान् देवसेनापति नेता देवस्थानभगवन्तः भुवनेश्वरी सम्प्रीतवीतशोककलामृतः भूतिविज्ञानकलिकः सोमरसार्घ्यतत्परः कुन्दारण्यमहाभागः कूलिवाकाप्रियङ्करः महाभोगसमाराध्य भगाराध्यो बृहत्तनुः ढागीनड्ढम्बुनाशश्चड्डामर्यादिविराजितः डमरुनादसुप्रीतो सूर्यतेजः सुप्रसन्नः देवाराध्य ऋषिश्रेष्ठः दक्षिणाम्नाय मङ्गलः देवादिदेवतनयो नारदाह्लादपिङ्गळः पायसान्नप्रियार्होर्ह प्रत्येकपूजाफलद पाशहस्तपाशनाडीपेशलो परमानन्दः नारदप्रेमभरतो भारतखण्डताण्डवः दामधरो दानकरो बालदामोदरः सहः आदित्यरूपो अभेद्यश्च ग्रहगणसुमधारी आदिशेषच्छत्रहितो आदिनारायणरूपः शैवः शैवक्रियाकर्म शक्तिः शाक्तेयकर्मणः शास्तारसोदरः पुण्यः शार्ङ्गधनुरूपधरः युवराजो युवप्रजप्रजातत्परसेवकः योगो योगफलदो योगिवर्ययोगेश्वरः पञ्चप्राणप्रियादर्शः पञ्चभूतसमन्वितः
पञ्चाब्दि पञ्चाग्निश्च पञ्चाङ्गसुगुणान्वितः पञ्चब्रह्म समाराध्य पञ्चहस्तेन पूजितः पञ्चबाणविरिञ्चात्म पञ्चामृतसागराशे विश्वमूर्तिर्विश्वकीर्तिर्विश्वदर्पार्तिमोचकः विश्वेश्वरकृपास्फूर्तिः श्रीमद्भागवतेश्वरः निश्चयाङ्गो निश्चिताज्ञो निश्चयच्छिन्नसंशयः निशाचरपतिध्वंसन्निस्त्रैगुण्यभवानलः ह्रीङ्कारो हुङ्कारतनो ह्रीं मनाकृष्टाट्टहासः हव्यवाहो हेमनिभो महाहैमवतीसुतः क्रोधाक्रोधक्रोडहस्तत्तपनोडुपकुण्डलः अक्रूरान्तर्गतः श्रीमान् अक्रमारिसुविक्रमः अशोकशोकहरण आशीर्वादप्रदायकः आश्रमश्रमदानश्च आश्रितकरुणाश्रयः वेदवेदाङ्गसम्पूज्य वर्चस्वी ब्रह्मवर्चस्वी वैद्यापूर्ववैद्यवरवेद्यो महावैद्यनाथः भद्रमूर्तिर्भद्रकीर्तिर्महिषभद्रासनाशे रुद्रप्रियरुद्रमूर्तिरौद्रभद्रकाळीप्रियः कालिकात्मबलाध्यक्ष कालीकूलीसमावृतः कूलिकुन्दारण्यराज कौळमार्गक्रियापदः मायाभोगफलकामवामसेव्य इभेक्षणः मायामोहिनी वरद मृणालो मदगर्वितः देवदेवेश निर्भिन्नो देवाङ्गो वेदवित्कविः देवस्थानपुराणेश प्रत्यक्षवर्तिष्णो ध्रुवः सनकादिऋषिध्येय नारदादिसुकीर्तितः तण्डुमद्दळताळज्ञो नर्तनावतारसुरः कुक्षिकल्पसमाधिस्थ प्रज्ञानगुणदायकः कुण्डलिनीतल्पस्थितभवसागरतारणः नाट्यप्रियो नाट्यतनो नानाभरणभूषितः नर्तनावतारस्वामिन्नारायणपदार्चितः सामभेददण्डप्रदो सामरस्य परायणः सदा सुमुखो हंसाङ्गो हंसयोगप्रचारकः कर्मा कर्मनियुक्ताङ्गो कृशकाश्यपपूजितः कर्पूरतिलकाञ्चितच्चाम्बेयकुसुमप्रियः अश्विनीक्षेत्रनिर्मग्न अश्वारूढपुरातनः ससुरासुररक्षसः साम्राज्यप्रदानाद्भुतः नेमिसूनुसेवकाङ्गकामी कर्ता कृतागमः गभस्तिहस्तगर्भस्थगम्भीरगगनचारी वासुदेव पुण्यफल वासवानुजतत्परः वनवासि बद्धश्रद्ध विशाखजनप्राप्यवान् गानप्रिय गानलोल गायकरत्नदायकः गानगन्धर्वसंसेव्य गानसुमार्चनप्रीतः महासेनसेनकरो महानर्तनसाक्षिणः नृत्यनाट्यवरो नर्तनाङ्गप्रदर्शनः पद्मदेव पद्मपूर पद्ममाल्याविभूषणः पवनानलश्रेष्ठाङ्ग पवमानसूक्तार्चितः
नित्यश्च ईश्वरः शुद्धः सर्वव्यापिनः शाश्वतः अमृतेनाप्लुदतीर्थ आदित्यवरेण्याभयः त्र्यम्बकदेवमनोज्ञत्रैगुण्यमनोनुकूलः क्षीरसमुद्रराजाङ्गो श्रीमन्नगरनायकः विराजो वीरपुरुषः सहस्राक्षः सहस्रजित् भूमेश भौमरूपश्च भूतादिपरिसेवितः पुरोहितदेवपतित्रैगुण्यपुरुषोत्तमः ज्वलन्तपिङ्गलजटमकुटकुण्डलधृतः विराडो विजयदिव्यो जय विजयसेवितः उतामृतत्व ईशान ऊतिबाधा प्रशमनः आदिदेवो देवभटो देवसेनाधिनायकः यज्ञमतन्वतः सन्तो वसन्तो हव्यवाहनः रूपरसगन्धस्पर्शतर्कविज्ञानसम्पदः राजवैश्यशूद्रतनो ब्राह्मणक्षत्रियमनुः दशदिशि वदनाङ्गो दशभुजः श्रीदेशिकः दर्शपूर्णमासः स्वाहा दार्शनिककुलदेवः प्रणवाकार ह्रीङ्कार प्रत्यक्ष प्रणवप्रियः प्रणवार्थप्रदानेश प्राणप्रयाणरक्षकः गुहावास महाश्वास ग्रहगणसंसेवितः महावक्त्रनीलबाल हुङ्कारार्णवनाडिकः भालचन्द्रार्कलोचनः शैलनिलयकेसरी शक्तगात्राग्निपीठस्थ रक्तवसनकोमलः मत्तकुञ्जरसञ्चारि वित्तफलप्रदायकः सत्तमः सप्तनिलयः सच्चिदानन्दरूपिणः रससारज्ञसन्तुष्ट रससंस्थितः सुन्दरः तरुपल्लवपुष्पश्च फलरूपगुणान्वितः बिन्दुनादज्ञविमलनादश्रवणफलदः कृपासागरमध्यस्थः करुणार्णवक्रियावरः मन्त्रमुखरिताह्लादमनुसिद्धिप्रदशीलः मेघनिलयमेरुस्थ मेधावीमयभूषणः सुखस्थस्थितिलक्षणचलनिश्चलनिर्गुणः सगुणात्मगुणाकारः सङ्गनिसङ्गसाक्षिणः वेदतत्त्वज्ञवैभवभक्तिमुक्तिप्रदायकः मन्त्रयज्ञतन्त्रयज्ञत्रयसिद्धिस्थसारज्ञः त्रिपुरेशपुरैश्वर्यकवचत्रयसंयुतः तर्कवादात्मशास्त्रज्ञ अर्ककोटिसमप्रभः कृत्तिकातारसंयुक्तकृत्तिवासकलायुतः लवणप्रियखट्वाङ्गो श्रवणसङ्गीतलोलः करकङ्कणरम्याङ्गतरुपल्लवचरणः वरनेत्रसरोरुहः किरीटमणिचकितः रत्नभूषणदेवांशो स्वप्नदर्शनकारकः पुष्पसौरभ्यसुदेह भूषितहेमपादुकः क्षेत्रनिलयक्षेत्रज्ञक्षेत्रपालादिपूजितः शशाङ्कशेखरप्राणः शास्त्रसहोदरदेवः भूमध्यगापभरण मृगलोचनभ्रमरः कमलार्चितस्वामिन् करकाशोभक्षितीशः गीतामृतश्रवणाङ्गवीतशोककलान्वितः क्रयविक्रयसन्तुष्टक्रयसाक्षिणकारकः भवबन्धकवैभव भवरोगविमोचकः
भाग्यप्रद भाग्यतार शरणं देहि मे स्वामी विष्णुमाये शरणं देहि मे स्वामी विष्णुमाये शरणं देहि मे स्वामी विष्णुमाये शरणं देहि मे स्वामी विष्णु